Hari Om Namaste. Let us chant Srimad Bhagavad Gita, 3rd chapter, Karma Yoga, Shlokas 15 and 16. Karma Brahmodbhavam Viddihi Brahmakshara Samudbhavam Tasmat Sarvagatam Brahma Nityam Yagne Pratishtitam Evam Pravartitam Chakram नानु वर्तयतेहयः अघायुरिन्द्रिया रामः मोघं पार्थ सजीवति कर्म ब्रह्मोद्भवं विद्धिः कर्म ब्रह्मोद्भवं विद्धिः ब्रह्माक्षरसमुद्भवं ब्रह्माक्षरसमुद्भवं तस्मात् सर्वगतं ब्रह्म तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितं नित्यं यज्ञे प्रतिष्ठितं एवं प्रवर्तितं चक्रं नानुवर्तयते हयः अघायुरिन्द्रिया रामः मोघं पार्थ स जीवति हरिः ओम्।